Welcome to Astroved. You're listening to Astroved's podcasts. ॐ श्री गुरुभ्यो नमः हरिः ॐ स्वामिये शरणमय्यप्पा हरिहरसुतने अय्यनय्यप्पने स्वामिये शरणमय्यप्पा अत श्री धर्मशास्त्र अय्यप्प दशकम् आशानुरूपफलधं चरणारविन्दबाजामपार करुणार्णवपूर्णचन्द्रं नासाय सर्वविपदामपि नौमि नित्यमीशान केशवभवम् भुवनैकनाथम् पिञ्चावळीवलयिता कलितप्रसून सञ्चातकान्तिभरभासुरकेशभारम् सिञ्जानमञ्जुमणिभूषणरञ्जिताङ्गम् चन्द्रावतं सहरिनन्दनम् आश्रयामि आलोलनीलललितालकहाररम्यमाकम्रनासामरुणाधर आयदाक्षम् आलम्भनं त्रिजगतां प्रमदादिनाथ मानम्रलोकहरिनन्दनम् आश्रयामि कर्णावलम्बिमणिकुण्डलभासमानगण्डस्थलम् समुदीदितानपुण्डरीकम् अर्णोजनाभहरयोरिव मूर्तिमन्तम् पुण्यादिरेकमिव भूतपतिम् नमामि उद्दण्डचारुभुजदण्डयुगाग्रसंस्थम् कोदण्डबाणमगितान्तमधान्तवीर्यम् उद्यत्प्रभापटलदीप्रमदभ्रसारम् नित्यम् प्रभातिमघम् प्रणतो भवामि मालेयपङ्कसमलङ्कृतभासमान दोरन्तरालतरालमलहारजालम् नीलादिनिर्मलदुकूलधरम् मुकुन्द कालान्तकप्रतिनिधिम् प्रणतोऽस्मि नित्यम् यत्पादपङ्कजयुगम् मुनयोऽप्यजस्रम् भक्त्या भजन्ति भवरोगनिवारणाय पुत्रम् पुरान्तकमुरान्तकयोरुधारम् नित्यम् नमाम्यहम् मित्रकुलान्तकम् तम् कान्तम् कलाय कुसुमाद्युतिलोभनीय कान्तिप्रवाहविलसत्कमनीयरूपम् कान्तातनुजासहितम् निखिलामयौग शान्तिप्रदम् प्रमथनाथमहम् नमामि भूतेश भूरि करुणामृतपूरपूर्ण वारान्निधे वरदा भक्तजनैकबन्धो परमहंस पायाद्भवान् प्रणतमेनमपारघोर संसारभीतमिह मम अखिलामयेभ्यः हे भूतनाथ भगवन् भवतीयचारुपदाम्बुजे भवतु भक्तिरसञ्चला मे नाथाय सर्वजगतां भजताम् भवाब्धिपोताय नित्यमखिलाङ्घभुवे नमस्ते। Thank you for listening to Astroved's podcast. Visit us at www.astroved.com to know more.